सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमस्य दशकस्य दशमः श्लोकः। ततस्त्वदीयादयि नाभिरन्ध्रादुदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्। पदच्छेदः। ततः त्वदीयात् अयि नाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्। अन्वयः। अयि ततः त्वदीयात् नाभिरन्ध्रात् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं किञ्चन दिव्यपद्मम् उदञ्चितम्। भगवतः ईक्षणानन्तरं किम् अभवत्? अथ नाभिपद्मद्वारा भगवतः सृष्टिप्रक्रियां वर्णयति। आदौ भगवतः नाभिरन्ध्रात् किञ्चन दिव्यपद्मम् उदञ्चितम्। अयि हे भगवन्, ततः अनन्तरं तव विलोकानन्तरं निजान्तस्थितेषु विश्वेषु दृष्टिदानानन्तरं त्वदीयात् नाभिरन्ध्रात् त्वत्सम्बन्धिनः नाभिरन्ध्रात् नाभि सुशिरात् नाभिद्वारात् किञ्चन दिव्यपद्मम् उदञ्चितम्। किञ्चन अनिर्वचनीयम् अवर्णनीयं किञ्चन दिव्यपद्मं दिव्यं पद्मम् अत्यद्भुतं कमलं दिव्यप्रकाशबाहुल्यात् सत्त्वमयम् अरविन्दम् उदञ्चितम् उदभूत् उद्भूतम्। उत्पूर्वात् अञ्चतेः कर्तरि क्तप्रत्ययान्तशब्दः। भगवन्नाभिकमलस्य विशेषमाह। कीदृशं दिव्यपद्मं? निलीननिःशेषपदार्थमाला संक्षेपरूपं दिव्यपद्मं मुकुलायमानं दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं। निलीनानां निःशेषाणां पदार्थानां या माला समूहः तस्याः संक्षेपरूपं सूक्ष्मरूपेण अवस्थानम्। त्वयि लयम् उपगतानां समस्तानां जीवानां तदुपभोग्यानां च वस्तूनां समूहस्य सूक्ष्मरूपम् इत्यर्थः। निःशेष प्रपञ्च बीजरूपं सकल जीवराशीनां समष्टिस्वरूपं दिव्यपद्मं पुनः मुकुलायमानं मुकुलम् इव आचरत्। क्यङ् प्रत्ययान्तः शब्दः। मुकुलावस्थया स्थितं कुड्मलरूपेण स्थितं दिव्यपद्मम् उदञ्चितम्। भागवते स पद्मकोशः सहसो उदतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः। आत्मयोनिः सः पद्मकोशः पद्ममुकुलम् अर्कः सूर्यः इव स्वरोचिषा स्वकान्त्या विशालं तत्सलिलं कारणजलं विद्योतयन् प्रकाशयन् कर्म प्रतिबोधनेन कालेन सहसा उदतिष्ठत्। सारं पश्यामः। अथ भगवतः नाभिसुशिरात् भगवति लीनानां सर्वेषां जीवानां तदुपभोग्यानां च वस्तूनां समूहस्य सूक्ष्मरूपं किञ्चन दिव्यपद्मम् उदभूत्। ततस्तुदीयादयि नाभिरन्ध्रादुदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्।
ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।